नमो नमः आयच्छद्भ्यश्च वो नमः व्याधेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः गणाभ्यस्तम् मदेभ्यश्च वो नमो नमः मृगेभ्यश्च वो नमो नमः सभ्यश्च मृभ्यश्च वो नमः जनाय नमः शीघ्रियाय दलेभ्याय ऊर्याय पुण्याय पुरुषाय दीप्याय नमः ज्येष्ठाय जगन्नाय नमः स्तुपाय च ओम हर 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 शंगाय च पशुपतये च नमः उग्राय च भीमाय च नमो मन्याय नमस्ते गत्याय च प्रवाह्याय च नमः किंशराय च क्षयनाय च नमः कपद्यने च पुलस्तये